गन्धागतपुष्पाणि गृहीत्वा ॐ उपाचारविवं देवा गृहाण परमेश्वर मया निवेदितं भक्त्या विश्वकल्याणहेतवे। ॐ दीप्यमानं नयनाभिरामं कस्तूरिकागन्धमयेन युक्तं विभिन्नपुष्पैरनुधावमानं सूर्यार्चने श्रीकुर्मावकीर्णं श्रीसूर्यादित्यमार्तण्डभैरवाय प्रकाशमूर्तये धूपार्थ्यर्चनपुष्पं नमः। धूपसंस्कारं कुर्यात्। ॐ वनस्पतिरसोदिव्यागन्धाढ्यसु मनोहर आग्रिय सर्वदेवानां धूपयं प्रतिगृह्यतां। गृणसूर्यादित्य सूर्यनारायणाय विधावनदेवताभ्यो धूपं स्वाहा। धूपाढ्याचमन्यं सुधा धूपमुद्रा प्रदर्श्य जलधारं दद्यात्। मुखभ्रन्तनवस्त्रं प्रदर्श्य गन्धेन करुष्टिविधाय पुष्पेण विहर्ज्य देवा सन्तोषो भव वरदो भव इति प्रार्थये। उपचारं मम देव गृहाण भो दिवाकर मया निवेदितं भक्त्या विश्वकल्याण हेतवे। दीपार्थपुष्पेणाभ्यर्च्य नमस्कारं कुर्यात्। ॐ सार्यं च वह्निसंयुक्तं वर्णिनां योजितं मया दीपं गृहाण देवे सत्रैलक्ष्यतिमिरागः। ॐ श्रीसूर्यादित्यमार्तण्डभैरवाय प्रकाशमूर्तये इदा दीपः स्वाहा। हृदय चंदन ॐ जय काश्यपनन्दन सप्त अस्वरधरादित एकचक्रधारी प्रभु एकचक्रधारी दुःखहारी सुखकारी दुःखहारी सुखकारी मानस मलहारी। ॐ जय कश्यपनन्दन सुरमुनि भूसुरवन्दित विमल विभवसाली प्रभु विमल विभवसाली अगदल दलन दिवाकर अगदल दलन दिवाकर दिव्य किरण माली। ॐ जय कश्यपनन्दन सकल सुकर्म प्रशमिता सविता सुखकारी प्रभु सविता शुभकारी विश्व विलोचन मोचन विश्व विलोचन मोचन भवबंधन भारी। ॐ जय कश्यपनन्दन। कमल समूह विकासक नाशक त्रयतापा प्रभु नाशक त्रयतापा। सेवत सहज हरत अति सेवत सहज हरत अति मन सिज संतापा। ओम जय कश्यप नंदन नेत्र व्याधि हर सुरवर भूपीड़ाहारी प्रभु भूपीड़ाहारी। वृष्टि विलोचन संतत वृष्टि विमोचन संतत परहित व्रतधारी। ओम जय कश्यप नंदन सूर्य देव करुणाकर अब करुणा कीजे प्रभु अब करुणा कीजे। हर अज्ञान मोह सब हर अज्ञान मोह सब तत्व ज्ञान दीजे। ओम जय कश्यप नंदन। कर्पूर गौरम करुणावतारम संसारसारं भुजगेन्द्रहारं शरणावसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरपूरेण मनोहरेण सुवर्णपात्रोत्तरसंस्थितेन प्रदीपभासा सदागतेन निराजनन्ते कुरतश्च पूर्वे निराजनन्त मङ्गल्यं कर्पूरेण समन्वितं चन्द्रार्कवर्णिषदृशं कर्पूरेण नमाम्यहम्। ओम अग्निदेवता पादो देवता सूर्यदेवता चन्द्रमा देवता भगवो देवता रुद्रा देवता स्म्या देवता मरुदो देवता विश्वे देवा देवता बृहस्पति देवता देवता चारुकेशो भस्वानि जो दिव्य तेज करकमलधृतान् वर्णवर्ण प्रभावी। आकाशावकाशाग्रापतिदिगमे भातिजश्चोदयात्यो शरमानन्द प्रदाता हरिहरनमिदा पातु मां विश्वचक्षु। ॐ नमः सवित्रे जगदेकचक्षुषे जगत्प्रसोदे स्थितिनाशहेतवे त्रयमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने जन्मण्डलं दीप्तिकरं विषाणं रत्नप्रभं दिभ्रमणाधिरूपं दारिद्र्यदुःखाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं देवगणेषु पूजितं विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं ज्ञानघनत्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं गूढमतिप्रबोधं धर्मस्य बुद्धिगुरुतेजनानं जस्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं व्याधिविनाशदक्ष्यं जदृग्जजोषामशुषं प्रकाशितं येन च भूर्भुवस्व पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं वेदविदो वदन्ति गायन्ति जच्चारणसिद्धसङ्गा यद्योगिनां योगजुषां च सङ्गा पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिमर्त्यलोके जत्कालकालकामनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं विष्णुचतुर्मुखाख्यं जदक्षरं पापहरं जनानां जत्कालकलपक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं विश्वसृजां प्रसिद्धामुत्मातिरक्षां प्रलयप्रगल्भं यस्मिन् जगत्सं हरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विभूततत्त्वं सूक्ष्मान्तरे योगपदानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। जन्मण्डलं ब्रह्मविदो विदन्ति गायन्ति यच्चारणसिद्धसङ्गा जन्मण्डलं वेदविदस्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं जन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं धियत्सदा शवितुमण्डलमध्यवर्ति नारायण सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारिहिरण्मयवपोधृतशङ्खचक्रः मुनिसूर्यादित्यमार्तण्डभैरवाय प्रकाशमूर्ते यजः प्रदक्षिणं पुष्पाञ्जलिं भूषणं प्रार्थनापूर्वक नमस्करोमि।